श्रीलक्ष्मीकवचं। श्रीमधुसूदन उवाच। ग्रहाणकवचं शक्र सर्वदुःखविनाशनं परमेश्वरिजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरादत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वेश्वरीयुतो विधिः बभूर्मनवः सर्वे सर्वेश्वरीयुतो यतः सर्वेश्वरीप्रसादस्य कवचस्य ऋषिर्विधिः पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरः सिद्धेश्वरी जपेष्वेव विनियोगः प्रकीर्तितः यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मी कमला पातु लोचनं केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीपद्मालयायै स्वाहा वक्ष सदावतु। पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वेश्वर्यप्रदं नाम कवचं परमाद्भुतं गुरुमभ्यर्च्य विधिवत् कवचं सरयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मी गृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीषु मन्दधि शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीलक्ष्मीकवचं। श्रीमधुसूदन उवाच। ग्रहाणकवचं शक्र सर्वदुःखविनाशनं परमेश्वरिजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरादत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वेश्वरीयुतो विधिः बभूर्मनवः सर्वे सर्वेश्वरीयुतो यतः सर्वेश्वरीप्रसादस्य कवचस्य ऋषिर्विधिः पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरः सिद्धेश्वरी जपेष्वेव विनियोगः प्रकीर्तितः यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मी कमला पातु लोचनं केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीपद्मालयायै स्वाहा वक्ष सदावतु। पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वेश्वर्यप्रदं नाम कवचं परमाद्भुतं गुरुमभ्यर्च्य विधिवत् कवचं सरयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मी गृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीषु मन्दधि शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीलक्ष्मीकवचं। श्रीमधुसूदन उवाच। ग्रहाणकवचं शक्र सर्वदुःखविनाशनं। परमेश्वरिजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वेश्वरीयुतो विधिः। बभूवुर्मनवः सर्वे सर्वेश्वर्ययुतो यतः सर्वेश्वर्यप्रसादस्य कवचस्य ऋषिर्विधिः। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरः। सिद्धेश्वरि जपेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मी कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीपद्मालयायै स्वाहा वक्ष सदावतु। पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं सरयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीषु मन्दधि शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीलक्ष्मीकवचं। श्रीमधुसूदन उवाच। ग्रहाणकवचं शक्र सर्वदुःखविनाशनं परमेश्वरिजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वेश्वरीयुतो विधिः। बभूवुर्मनवः सर्वे सर्वेश्वर्ययुतो यतः सर्वेश्वर्यप्रसादस्य कवचस्य ऋषिर्विधिः। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरः। सिद्धेश्वरि जपेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मी कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीपद्मालयायै स्वाहा वक्ष सदावतु। पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं सरयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीषु मन्दधि शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीलक्ष्मीकवचं। श्रीमधुसूदन उवाच। ग्रहाणकवचं शक्र सर्वदुःखविनाशनं परमेश्वरिजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वेश्वरीयुतो विधिः। बभूर्मनवः सर्वे सर्वेश्वरीयुतो यतः सर्वेश्वरीप्रसादस्य कवचस्य ऋषिर्विधिः। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरः सिद्धेश्वरी जपेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मी कमला पातु लोचनं केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीपद्मालयायै स्वाहा वक्ष सदावतु। पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वेश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं सरयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीषु मन्दधि शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीलक्ष्मीकवचं। श्रीमधुसूदन उवाच। गृहाणकवचं शक्र सर्वदुःखविनाशनं परमेश्वरिजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरादत्तं संसारे च जलप्लुते। यद्धृत्वा जगतां श्रेष्ठः सर्वेश्वरीयुतो विधिः। बभूर्मनवः सर्वे सर्वेश्वरीयुतो यतः सर्वेश्वरीप्रसादस्य कवचस्य ऋषिर्विधिः। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरः सिद्धेश्वरी जपेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मी कमला पातु लोचनं केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीपद्मालयायै स्वाहा वक्ष सदावतु। पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वेश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं सरयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीषु मन्दधि शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीलक्ष्मीकवचं। श्रीमधुसूदन उवाच। गृहाणकवचं शक्र सर्वदुःखविनाशनं परमेश्वरिजनकं सर्वशत्रुविमर्दनं ब्रह्मणे च पुरादत्तं संसारे च जलप्लुते। यद्धृत्वा जगतां श्रेष्ठः सर्वेश्वरीयुतो विधिः। बभूर्मनवः सर्वे सर्वेश्वरीयुतो यतः। सर्वेश्वर्यप्रसादस्य कवचस्य ऋषिर्विधिः। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरः। सिद्धेश्वरि जपेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मी कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीपद्मालयायै स्वाहा वक्ष सदावतु। पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वेश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं सरयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीषु मन्दधि शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीलक्ष्मीकवचं। श्रीमधुसूदन उवाच। गृहाणकवचं शक्र सर्वदुःखविनाशनं परमेश्वरिजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते। यद्धृत्वा जगतां श्रेष्ठः सर्वेश्वरीयुतो विधिः। बभूवुर्मनवः सर्वे सर्वेश्वर्ययुतो यतः। सर्वेश्वर्यप्रसादस्य कवचस्य ऋषिर्विधिः। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरः। सिद्धेश्वरि जपेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मी कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीपद्मालयायै स्वाहा वक्ष सदावतु। पातु श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वेश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं सरयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीषु मन्दधि शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। श्रीलक्ष्मीकवचं। श्रीमधुसूदन उवाच। गृहाणकवचं शक्र सर्वदुःखविनाशनं परमेश्वरिजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते। यद्धृत्वा जगतां श्रेष्ठः सर्वेश्वरीयुतो विधिः। बभूवुर्मनवः सर्वे सर्वेश्वर्ययुतो यतः। सर्वेश्वर्यप्रसादस्य कवचस्य ऋषिर्विधिः। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरः। सिद्धेश्वरि जपेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मी कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीपद्मालयायै स्वाहा वक्ष सदावतु। पातो श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं सरयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीषु मन्दधि शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। ग्रहाणकवचं शक्र सर्वदुःखविनाशनं परमेश्वरिजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वेश्वरीयुतो विधिः। बभूवुर्मनवः सर्वे सर्वेश्वर्ययुतो यतः सर्वेश्वर्यप्रसादस्य कवचस्य ऋषिर्विधिः। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरः सिद्धेश्वरि जपेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मी कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया जगत्प्रसूर्गण्डयुग्मं स्कन्दं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीपद्मालयायै स्वाहा वक्ष सदावतु। पातो श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वैश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं सरयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीषु मन्दधि शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। ग्रहाणकवचं शक्र सर्वदुःखविनाशनं परमेश्वरिजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वेश्वरीयुतो विधिः। बभूवुर्मनवः सर्वे सर्वेश्वर्ययुतो यतः सर्वेश्वर्यप्रसादस्य कवचस्य ऋषिर्विधिः। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरः सिद्धेश्वरि जपेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया नासिकां पातु मे लक्ष्मी कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसूर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीपद्मालयायै स्वाहा वक्ष सदावतु। पातो श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वेश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं सरयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीषु मन्दधि शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः। ग्रहाणकवचं शक्र सर्वदुःखविनाशनं परमेश्वरिजनकं सर्वशत्रुविमर्दनं। ब्रह्मणे च पुरा दत्तं संसारे च जलप्लुते यद्धृत्वा जगतां श्रेष्ठः सर्वेश्वरीयुतो विधिः। बभूवुर्मनवः सर्वे सर्वेश्वर्ययुतो यतः सर्वेश्वर्यप्रसादस्य कवचस्य ऋषिर्विधिः। पङ्क्तिश्छन्दश्च सा देवी स्वयं पद्मालयासुरः। सिद्धेश्वरि जपेष्वेव विनियोगः प्रकीर्तितः। यद्धृत्वा कवचं लोकः सर्वत्र विजयी भवेत्। मस्तकं पातु मे पद्मा कण्ठं पातु हरिप्रिया। नासिकां पातु मे लक्ष्मी कमला पातु लोचनं। केशान् केशवकान्ता च कपालं कमलालया। जगत्प्रसूर्गण्डयुग्मं स्कन्धं सम्पत्प्रदा सदा। ॐ श्रीं कमलवासिन्यै स्वाहा पृष्ठं सदावतु। ॐ श्रीपद्मालयायै स्वाहा वक्ष सदावतु। पातो श्रीर्मम कङ्कालं बाहुयुग्मं च ते नमः। ॐ ह्रीं श्रीं लक्ष्म्यै नमः पादौ पातु मे सततं चिरम्। ॐ ह्रीं श्रीं नमः पद्मायै स्वाहा पातु नितम्बकम्। ॐ श्रीं महालक्ष्म्यै स्वाहा सर्वाङ्गं पातु मे सदा। ॐ ह्रीं श्रीं क्लीं महालक्ष्म्यै स्वाहा मां पातु सर्वतः। इति ते कथितं वत्स सर्वसम्पत्करं परं सर्वेश्वर्यप्रदं नाम कवचं परमाद्भुतं। गुरुमभ्यर्च्य विधिवत् कवचं सरयेत्तु यः कण्ठे वा दक्षिणे बाहौ स सर्वविजयी भवेत्। महालक्ष्मीगृहं तस्य न जहाति कदाचन तस्य छायेव सततं सा च जन्मनि जन्मनि। इदं कवचमज्ञात्वा भजे लक्ष्मीषु मन्दधि शतलक्ष्यप्रजप्तोऽपि न मन्त्रः सिद्धिदायकः।